दिवः पवते पवते दिवो दिवः पवते कृत्यः पवते पवते कृत्याः कृत्यो रसो रसः कृत्यः कृत्यो रसाः दक्षो दक्षो रसो रसो दक्षाः दक्षो देवानां देवानां दक्षो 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 देवानां देवानां दक्षो दक्षो देवानामनुमाद्यो नमाद्यो देवानां देवानामनुमाद्याः अनुमाद्यो द्रभिर्द्रभिरनुमाद्यो अनुमाद्यो द्रभेः अनुमाद्य इत्यनुमाद्याः द्रभिरिति द्रभेः हरिसृजानसृजानो हरिर्हरिसृजानः सृजानो अद्योत्यस्रजानस्रजानो अत्याः नाद्योत्यो न न सत्त्वभिः सत्त्वभिर्न न सत्त्वभिः सत्त्वभिः सत्त्वभिर्वृथा सत्त्वभिरिति सत्त्वाभिः पाजांसि पाजांसि वृथा वृथा पाजांसि पाजांसि कृणुते कृणुते पाजांसि पाजांसि कृणुते नदीषु नदीषु कृणुते कृणुते नदीषु नदेष्विति नदेषो नदीष्वा नदेष्वा नदेषु नदेष्वा शोदो न शोदः शोदो न धत्ते धत्ते न धत्ते दत्ताजुधा जुधा धत्ते दत्ताजुधा गभस्यो राजुधा जुधा गभस्यो गभस्यो स्वा अस्वा अर्गभस्योर्गभस्यो स्वाहा अस्तिषा आसन् सिससा आसन् स्वा अस्वा अस्तिषा आसन् स्वा अरिते स्वाहा आसन् रथिरस्तिषा आसन् सिषा आसन् रथिरः सिसा आसन्निति सिसा आसन् गविष्टिषु गविष्टिषु रथिरो गविष्टिषु गविष्टिष्मिति ज्योतिष्टिषो इन्द्रस्य जुष्मम् जुष्ममिन्द्रस्येन्द्रस्य जुष्मम् नीरजन् शुष्मम् शुष्ममीरजन् नीरयन्नपस्युभिरपस्युभिरीरयन्नपस्युभिः अपस्युभिरिन्दुरपस्युभिरपस्युभिरिन्दोः इन्दर हिन्वानो हिन्वान इन्दरिन्दर हिन्वानः हिन्वानो अज्यते अज्यते हिन्वानो हिन्वानो अज्यते अज्यते मनीषिभिर्मनीषिभिरज्यते अज्यते मनीषिभिः मनीषिभिरिते मनीषिभिः सोमेन्द्रस्येन्द्रस्य सोमा पवमानः पवमानः सोम सोम पवमानः पवमान ऊर्मिणोर्मिणा पवमानः पवमान ऊर्मिणा ऊर्मिणा आतविष्यमाणस्तविष्यमाण ऊर्मिणोर्मिणा आतविष्यमाणः विष्यमानो जठरेषु जठरेषु तविष्यमाणस्तविष्यमानो जठरेषु जठरेषु जठरेष्वाविषा प्रणो नः प्रप्ರಣः पिन्वनो नः पिन्वा विद्युद्विद्युत्पिन्व पिन्व विद्युत् विद्युदभ्रेवाभ्रेव विद्युद्विद्युदभ्रेव विद्युत् अभ्रेव रोदसी रोदसी अभ्रेवाभ्रेव रोदसी अभ्रवेद्यभ्रा इव रोदसी धिया धिया रोदसी रोदसी धिया रोदसे इति रोदसे धियानन धिया धियान नवाजान् वाजान् नवाजान् वाजान् उपोपवाजान् वाजान् उपा उपमासि मास्योपमासे मासि शश्वतः शश्वतो मासि मासि शश्वतः शश्वत इति शश्वतः विश्वस्य राजा राजा विश्वस्य विश्वस्य राजा राजा पवते पवते राजा राजा पवते स्वरदृशः स्वरदृशः पवते पवते स्वरदृशः स्वरदृशऋतस्य ऋतस्य स्वरदृशः स्वरदृशऋतस्य स्वरदृश इति स्वः दृशाः ऋतस्य धीतिम् धीति ऋतस्य ऋतस्य धीतिम् धीतिमृषिषा ऋषिषा धीतिमृषिषा ऋषिषाणवीवशदवीवशदृषिषाणवीवशत् अवीवशदित्यवीवशत् सूर्यत्यदोर्यत्यजोजः सूर्यस्य सूर्यस्यासिरेणासिरेण सूर्यस्य सूर्यस्यासिरेण सिरेण मृज्यते मृज्यते सिरेणासिरेण मृज्यते मृज्यते पिता पिता मृज्यते मृज्यते पिता पितामतेनां मतेनां पिता पितामतेनां मतीनां समष्टकाव्यो समष्टकाव्यो मतीनां मतीनां समष्टकाव्यः समष्टकाव्य इत्यसमष्टकाव्यः विषेव यूथा यूथा विषेव विषेव यूथा वृषा इव यूथा परि परि
यूथा यूथा परि परिकोशं कोशं परिपरिकोशम् कोशमर्षस्य ऋषसि कोशं कोशमर्षसि अर्षस्य पामपामर्षस्य ऋषस्य उपस्थ उपस्थे पामपामुपस्थे उपस्थे वृषभ वृषभ उपस्थ उपस्थे वृषभः उपस्थ इत्युपस्थे वृषभः कनिक्रदत् वृषभो वृषभः कनिक्रदत् कनिक्रददिति कनिक्रदत् इन्द्रायेन्द्राय स इन्द्राय इन्द्राय पवसे पवस इन्द्रायेन्द्राय पवसे मत्सरिन्तमो मत्सरिन्तमः पवसे पवसे मत्सरिन्तमः मत्सरिन्तमो यथा यथा मत्सरिन्तमो मत्सरिन्तमो यथा मत्सरिन्तम इति मत्सरिन्तमः यथा जेषाम यथा यथा जेषाम समिथे समिथे जेषाम समिथे समिथे त्वोतयः समिथे समिथे त्वोतयः समिथ इति समिथे त्वोतय इति एष प्रप्रैष एष प्रकोशे कोशे प्रप्रकोशे कोशे मधुमान् मधुमान् कोशे कोशे मधुमान् मधुमान् अतिक्रददतिक्रदन् मधुमान् मधुमान् अतिक्रददत् मधुमान् इति मधुमान् इन्द्रस्याचिक्रददतिक्रददिन्द्रस्य इन्द्रस्य वज्रो वज्र इन्द्रस्येन्द्रस्य वज्राः वज्रो वपुषो वपुषो वज्रो वज्रो वपुषः वपुषो वपुष्टरो वपुस्तरो वपुषो वपुषो वपुष्टरः वपुस्तर इति वपुस्तरः अभेमेमभ्या ऋतस्य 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 तुदुधास्तु दुधाः ऋतस्य ऋतस्य तुदुधाः ऋतश्च्युतो ऋतश्च्युतः सुदुघाः सुदुघाः ऋतश्च्युताः सुदुधा इति सुदुधाः ऋतश्च्युतो वाश्रा वाश्रा घृतश्च्युतो घृतश्च्युतो वाश्रा ऋतस्तुत इति घृतश्रुताः वाश्रा अर्षन्ति अर्षन्ति वाश्रा वाश्रा अर्षन्ति अर्षन्ति पदसेव पदसेवार्षन्त्यर्षन्ति पदसेव पयसेव धेनवो धेनवः पयसेव पयसेव धेनवः पदसेवेति पदसा इव धेनव इति धेनवः पूर्व्यः पूर्व्यः सदपूर्व्यः पूर्व्यः पवते पवते पूर्व्यः पूर्व्यः पवते पवते जञ्जम् पवते पवते जम् यन्दिवो दिवो यन्दिवः दिवस्पति परिदिवो दिवस्पति परिश्येनः श्येनः परिपरिश्येनः श्येनो मथाजन् मथाजच्छ्येनः श्येनो मथाजत् मथायदिषित इषितो मथायन्मथायदिषितः स्थिरस्थिरस्थिरस्थिरः स्थिरस्थिरो रजाः इति रजाः मध्वस्य समध्वाः मध्वाजुपते जुपतः मध्वो मध्वाजुपते आयुवते वेविजानो वेविजानो जुपते जुपते वेविजानः वेविजान इति द्वेविजानो वेविजान इति प्रधानो प्रधानो अरजप्रधानो रस्तरस्तः प्रजानो प्रजानो रस्तोः रस्तं मनसा मनसास्तुरस्तं मनसा मनसा मनसाः बिभ्युषा बिभ्युषाः बिभ्युषा बिभ्युषेते बिभ्युषाः नस्ते तेनाः पूर्वासः पूर्वासो नः पूर्वासः उपरास उपरासः पूर्वासः पूर्वास उपरासः उपरास इन्दव इन्दव उपरास उपरास इन्दवः इन्दवो महे मह इन्दव इन्दवो महे महे वाजाय वाजाय महे महे वाजाय वाजाय धन्वन्तु धन्वन्तु वाजाय वाजाय धन्वन्तु धन्वन्तु गोमते गोमते धन्वन्तु धन्वन्तु गोमते गोमत इति गोमते ईक्षेण्यासो अह्यो ओज्ञ ईक्षेण्यास ईक्षेण्यासो अह्याः अह्यो ओननाह्यो ओह्यो ओना नचारवश्चारवो नचारवः चारवो ब्रह्म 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 ब्रह्मचारवश्चारवो ब्रह्म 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 ये ब्रह्म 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 ये ब्रह्म ब्रह्मेति ब्रह्म ब्रह्म जुजुषुर्ये जुजुषुः अयन्नो नो यमजन्नाः विद्वान् विद्वान् नो विद्वान् वनवद्वनवद् विद्वान् विद्वान् वनवत् वनवद्वनश्रुतो वनश्रुतो वनवद्वनः
वनवद्वनुष्यतः वनश्यत इन्दुरिन्दर वनश्यतो वनश्यत इन्दोः इन्दुस्सत्राचा सत्राचेन्दुरिन्दुस्सत्राचा सत्राचा मनसा मनसा सत्राचा सत्राचा मनसा पुरष्टुतः पुरस्सुतो मनसा मनसा पुरष्टुतः पुरस्सुत इति पुरस्सुतः इनस्य योय इनस्य यस्सतमे सतमे जो यस्सतमे सदने गर्भं सदने गर्भं गर्भमादथ आदथे गर्भं गर्भमादथे आदथे गवाङ्गवामादथ आदथे आदथ इत्यादथे गवाङ्गवामरुब्जं रुद्रमभ्या अभ्यरुब्जमरुब्जमभे अभ्यर्षत्यर्षत्यभ्या अभ्यर्षति अर्षतुं व्रजं व्रजमर्षत्यर्षतुं व्रजं व्रजमिदं व्रजं तद्रद्दिवो दिवश्चक्रश्चक्रद्दिवः पवते पवते दिवो दिवः पवते पवते कृत्यः कृत्यः पवते पवते कृत्याः रसः कृत्यः कृत्यारसाः महान् महान् रसो रसो महान् अदब्धो दब्धो महान् महादब्धः दब्धो वरुणो वरुणो दब्धो दब्धो वरुणः वरुणो हुरुक् हुरुक् वरुणो वरुणो हुरुक् हुरुग्यते जते हुरुक्खरुग्यते असा विमित्रो मित्रो साव्यसा विमित्रः मित्रो वृजने च मित्रो मित्रो वृजनेषु वृजनेषु जग्निजो जग्निजो वृजनेषु वृजनेषु जग्निजाः न योथे योथेन न योथे वृषजर्योथे योथे वृषजः वृषजः कनिक्रदः कनिक्रदः वृषजः वृषजः कनिक्रदः वृषजदिते वृषायुः कनिक्रददिति कनिक्रदः प्रराजा राजा प्रप्रराजा राजा वाचं वाचं राजा राजा वाचं वाचं जनयन् जनयन् वाचं वाचं जनयन् जनयन्न शिष्यदत शिष्यदत् जनयन् जनयन्न शिष्यदत् अशिष्यदपो शिष्यदशिष्यदपः अशिष्यदत् अपोवसानोवसानोपो ओपोवसानः अभिगागा अभ्या अभिगाः यक्षति यक्षति गागा यक्षति रक्षते ते रक्षते गृह्णाति रिप्रं रिप्रं गृह्णाति गृह्णाति रिप्रं रिप्रमविरवे रिप्रं रिप्रमवेः यस्यास्याविरविरस्य अस्यतान् वा अस्यास्यतान् वा शुद्धः शुद्धस्तान् वा शुद्धः शुद्धो देवानां देवानां शुद्धः शुद्धो उपजाति जात्युपजाते निष्कृतं निष्कृतं याति याति निष्कृतं कृतमिति निः कृतम् इन्द्राय सोम सोमेन्द्रायेन्द्राय सोम सोमपरि परि सोम सोमपरि सिद्ध्यसे सिद्ध्यसे परिपरिषिध्यसे सिद्ध्यसेन्द्रभेन्द्रभिर्सिद्ध्यसे सिद्ध्यसेन्द्रभेः नृचक्षा नृचक्षा इन्द्रभेः ऊर्मिर्ऊर्मिर्नृचक्षा नृचक्षा ऊर्मिः रक्षा इतेन्द्रतक्षाः ऊर्मिः कविः कविरोर्मिरोर्मिः कविः कविरज्यसे ज्यसे कविः कविरज्यसे ज्यसे वने वने ज्यसे ज्यसे वने वन इति वने ऊर्मिर्हिः ऊर्मिः ऊर्मिर्हिः श्रुतयः श्रुतयस्तेते श्रुतयः सन्ति सन्तः श्रुतयः सन्ति सन्ति यातवे यातवे सन्ति सन्ति यातवे जातवे सहस्रं सहस्रं जातवे जातवे सहस्रं सहस्रमश्वाः सहस्रं सहस्रमश्वाः अश्वाहरजो अश्वाहरजः हरयश्च मोषदश्च मोषदो हरयो हरयश्च मोषदाः मोसदलिते च मोसदाः समुद्र्याः अप्सरसोऽप्सरसः समुद्र्याः समुद्र्याः अप्सरसाः मनीषिणं मनीषिणमप्सरसो अप्सरसो मनीषिणम् मनीषिणमासीना आसीना मनीषिणं मनीषिणमासीना आसेना अन्तरन्तरासेना आसेना अन्तः अन्तरभ्या अभ्या अन्तरन्तरभि अभिसोमं सोममभ्या अभिसोमम् सोममक्षरम् अक्षरम् सोमक्षरम् अक्षरं नित्यक्षरम् तायीलिमितास्तायी
हें हिन्वन्ति हिन्वन्ति में हिन्वन्ति हिन्वन्ति हर्म्यस्य हर्म्यस्य हिन्वन्ति हिन्वन्ति हर्म्यस्य हर्म्यस्य दक्षिणं दक्षिणं हर्म्यस्य हर्म्यस्य दक्षिणं दक्षिणी याजन्ते याजन्ते दक्षिणीं दक्षिणी याजन्ते याजन्ते सुम्नं सुम्नं यातं ते जातं ते सुम्नां सुम्नं पवमानं पवमानं सुम्नं सुम्नं पवमानं पवमानमक्षरमक्षरं पवमानमक्षताम् अक्षितमित्यक्षितं गोदिन्नो नो गोदिन्नाः गोदिति गोदित तत्त्वमत्त्वमो नो नत्त्वमः देवासो देवासो यञ्जं देवासाः देवासश्चक्रिरे चक्रिरे देवासो देवासश्चक्रिरे पीतजे पीतजे चक्रिरे चक्रिरे पीतजे पीतये मदं मदं पीतये पीतये मदं मदं स्वादिष्ठं स्वादिष्ठं मदं मदं स्वादिष्ठम् स्वादिष्ठं द्रप्सं द्रप्सं स्वादिष्ठं स्वादिष्ठं द्रप्सं द्रप्समरुणमरुणं द्रप्सं द्रप्समरुणम् अरुणं मयो भुवमरुणमरुणं मयो भुवं मयो भुवमिते मजः भुवम् एतानि सोमसो मैतान्येतानि सोमा पवमानः पवमानः सोम सोम पवमानः पवमानो अस्मजुरस्मजुः पवमानः पवमानो अस्मजुरो स्वजः सत्यानि सत्यान्यस्मजरस्मजः सत्यानि अस्मयुरित्यस्मयो सत्यानि कृण्वन् कृण्वन् सत्यानि सत्यानि कृण्वन् कृण्वन् द्रविणानि द्रविणानि कृण्वन् कृण्वन् द्रविणानि द्रविणान्यर्षत्यर्षति द्रविणानि द्रविणान्यर्षसे अर्षसे कर्षसे जहि चत्रं छत्रं जहि जहि चत्रं शत्रमन्तिके दिगे छत्रं शत्रमन्तिके अन्तिके दोरके दोरके अन्तिके अन्तिके दोरके दोरके च दोरके दोरके च तजोजस्ततजः उर्वे मुर्वे योज उर्वे मृग्वेङ्गव्योतिङ्गव्योतिमग्वे मृग्वेङ्गव्योतिम् अभयोदिमभयमभयङ्गव्योदिङ्गव्योदिमभयम् अभयं च चापदमभयं च नश्च जनः नस्कृतिग्रथिनो नस्कृते अचोदसो नो नो चोदसो अचोदसो नः धन्वन्तव इन्दवो धन्वन्तो धन्वन्तिन्दवः प्रभुवानासत्सुवानासः प्रप्लसुवानासाः बृहद्दिवेषु बृहद्दिवेषु सुवानासः सुवानासो बृहद्दिवेषु बृहद्दिवेषु हरजो हरजो बृहद्दिवेषु बृहद्दिवेषु हरजः बृहद्दिवेष्विदे बृहद्दिवेषु हरदिति हरजः विचाचामि विचा तनसन्नसंश्चतनसन् नशन्नो नशन्नशन्नः इषो नो नमिषः इशोरातय इश इशोरातयः रातजोर्जो ओर्जोरातजोरातजोर्जः हर्यो नशन्दनशन्तार्यो सनिषन्दसनिषन्दसनिषन्दनसन्दनसन्दसनिषन्ता सनिषन्दनो नः सनिषन्द सनिषन्दनः नोसिजो नो नोसिजाः प्रणो नः प्रप्ರಣಾः धन्वन्तु धन्वन्तु नो नो धन्वन्तु धन्वन्विन्दव इन्दवो धन्वन्तु धन्वन्विन्दवः इन्दवो मदच्युतो मदच्युत इन्दव इन्दवो मदच्युताः मदच्युतोऽसनाथना मदच्युतोऽसना मदच्युत इति मदच्युताः वासनाथना वा भागेभिर्येभिर्वा भागेभिः जयभिरन्मतोन्मतो जयभिर्जयभिरन्मतः अर्वतो जुनीमसि जुनीमस्यर्वतोऽर्वतो जुनीमसि जुनेमसे ते जुनेमसे मत्तस्य मत्तस्य तिरस्तिरो मत्तस्य मत्तस्य कस्य कस्य मत्तस्य मत्तस्य कस्य कस्यचित् कस्य कस्यचित् परिह्वृतिं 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 वयं वयं परिह्वृतिं परिह्वृतिं वयं परिह्वृतिमिति परिह्वृतिं वयं धनानि धनानि वयं वयं धनानि धनानि विश्वथा विश्वथा धनानि धनानि विश्वथा विश्वथा भरेमहि भरेमहि विश्वथा विश्वथा भरेमहि भरेमहे भरेमहे स्वस्याः उतो तस्वस्याः स्वस्या अरात्याः अरात्या अरिररात्या अरात्या अरिः
सस उत उतान्यस्य अन्यस्य उदोतान्यस्य अन्यस्य अन्यस्य अरात्या मृको मृकोरात्या अपरात्या मृगाः मृको हे हीषा सा हि हीषाः सः तन्वन्दन तन्वन्दन्वन्ना तृष्णा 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 संसन् तृष्णा तृष्णा समरेतारेतसं समरेता रेततां स्वानरेतारेतताम् अभ्या अभितां सां अभे अभिसोम सोमाभ्या अभिसोम सोमदहि जहि सोम सोमदहि जहि पवमान पवमान जहि जहि पवमान पवमान दुराध्यः पवमान पवमान दुराध्याः दुराध्या इति दुः आध्याः नाभा नाभा ते ते नाभा परमः परमो नाभा नाभा परमः परमो यो यः परमः परमो यः आददे यो आददे आददे पृथिव्या पृथिव्या आदद आददे पृथिव्या आददित्या ददे पृथिव्यास्ते ते पृथिव्या पृथिव्यास्ते रुदुहस्ते ते रुदुः रुदुहस्सानविसानविरुदुः रुदुहस्सानवि विक्षिपः क्षिपस्तानविसानविक्षिपाः क्षिप इति क्षिपाः द्रजस्त्वाद्रजोद्रजस्त्वा वप्सति वप्सति त्वा वप्सति वप्सति गार्गर्वप्सति वप्सति गाः गोरध्यति गोर्गोरधि अजित्वदित्वद्यध्यथित्वदे पच्या अप्स्वा अप्सुत्पदित्पच्या अप्सु अप्सत्पात्वाप्स्वा अप्सत्पा अप्स्वित्यप्सु स्वाहत्तैर्हत्ते स्वात्वाहत्तैः हस्तैर्हस्तैर्हस्तैर्दुदुः मनीषिणा मनीषिणा दुदुहर्दुदुहर्मनीषिणाः मनीषिण इति मनीषिणाः एताते एत एवैवाते इन्दो ते त इन्दो शुभ्वं शुभ्वमिन्दविन्दो शुभ्वम् शुभ्वं सुपेशतं सुपेशतं शुभ्वं शुभ्वं सुपेशतम् सुपेशतं रसं रसं सुपेशतं सुपेशतं रसं रसं तुञ्जन्ते तुञ्जन्ते रसं रसं तुञ्जन्ते प्रथमा प्रथमा अभिश्रया अभिश्रयः प्रथमा प्रथमा अभिश्रयाः निदं पवमान पवमान निदं पवमान पवमान निपवमान पवमानने आविराविस्तारिजस्तारिष आविः ते सुष्मस्ते ते सुष्माः भवतु प्रजः प्रजा भवतु भवतु प्रजः भवति मदाः सोमस्य धारा भवते भवते धारा धारा भवते विचक्षसो विचक्षसः पवते विचक्षसाः ऋतेन ऋतेन वृचक्षसो वृचक्षस ऋतेन देवान् देवान् ऋतेन ऋतेन देवान् दिवो दिवो हवते हवते दिवः परे परे रवथे नावे समुद्रासो दिद्युते समुद्रासाः सबनानि सबनानि नन सबनानि विव्यतुः अघ्न्या अभे अभ्यनो शतानो शताभ्या अभ्यनो शता अनो शताजो हतमजो हतमनो शतानो शताजो हतम् अयो हतञ्जोनिमयो हतमयो हतञ्जोनिम् अयो हतमित्यजा हतम् योनिमारो हसिरो हस्यायो नियोनिमारो आरो हसे हसिद्ध्यमान्यमाङ्ग्रो हसिरो हसिद्ध्यमान् यमानिद्योत्मान आयुरायुर्भगवानामायो आयुप्रत
प्रतिरन्नाजुराजः प्रतिरन् प्रतिरन्महिमहि प्रतिरन्महि प्रतिरन्निति प्रतिरन् श्रवश्रवो महिमहि श्रवाः इन्द्राजेन्द्राजत्रवत्रव इन्द्राज सोम सोमेन्द्रायेन्द्राय सोम पवसे पवसे सोम सोम पवसे वृषा वृषा पवसे पवसे वृषा मदो मदो वृषा वृषा मदाः इन्द्रस्येन्द्रस्येन्द्रस्य इन्द्रस्य कुक्षा कुक्षेन्द्रस्येन्द्रस्य कुक्षा पवते पवते कुक्षा कुक्षा पवते पवते मदिन्दमो मदिन्दमः पवते पवते मदिन्दमः मदिन्दमोर्जमोर्जं मदिन्दमो मदिन्दमोर्जं मदिन्दममिति मदिन्दमः ऊर्जम्बसानो वसान ऊर्जमोर्जं वसानः श्रवसे श्रवसे वसानो वसान श्रवसे श्रवसेतु मङ्गलं तु मङ्गलश्रवसे श्रवसेतु मङ्गलाः मङ्गल इति मङ्गलाः प्रत्यङ्क्षर प्रत्यङ्क्षः सविश्वा विश्वा सविश्वा विश्वा भुवना भुवना विश्वा विश्वा भुवना भुवनाभ्या अभिभुवना भुवनाभि अभिवप्रथे वप्रथेभ्या अभिवप्रथे वप्रथे क्रीडन् क्रीडन् वप्रथे वप्रथे क्रीडन् क्रीडन् हरिः हरिः क्रीडन् क्रीडन् हरेः हरिरत्योत्यो हरिरहरिरत्याः यस्यन्दते स्यन्दते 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 वृषा वृषा स्यन्दते स्यन्दते वृषा यते वृषा त्वा तन्तन्ता देवेभ्यस्त्वा देवेभ्यः देवेभ्यो मधुमत्तमं मधुमत्तमं देवेभ्यो देवेभ्यो मधुमत्तमं मधुमत्तमन्नरो नरो मधुमत्तमं मधुमत्तमन्नराः मधुमत्तममिति मधुमत्तमं नरः सहस्रधारं नरो नरः सहस्रधारं सहस्रधारं दुहते दुहते सहस्रधारं सहस्रधारं दुहते सहस्रधारमिति सहस्रधारं दुहते दश दश दुहते दुहते दश दशक्षिपः क्षिपो दशक्षिपाः क्षिप इति क्षिपाः प्रत्यतः प्रत्यतः सोमदोम प्रत्यतः प्रच्युतो ग्रामभिर्ग्रामभिः प्रच्युतः प्रच्युतो ग्रामभिः प्रत्यत इति प्रच्युतः ग्रामभिः सुतः सुतो ग्रामभिर्ग्रामभिः सुतः ग्रामभिरिति ग्रामभिः सुतो विश्वान् विश्वान् सुतः सुतो विश्वान् विश्वान् देवान् देवान् विश्वान् विश्वान् देवान् आपवस्वा देवान् देवान् आपवस्वा आपवस्वा सहस्रजित् पवस्वादहस्रजित् सहस्रजित् पवस्वपवस्वादहस्रजित् सहस्रजिदिति सहस्राजित् हस्तिनो हस्तिनत्वा त्वा हस्तिनाः हस्तिनो मधुमन्तं मधुमन्तं हस्तिनो हस्तिनो मधुमन्तं मधुमन्तमन्त्रिभिरद्रिभिर्मधुमन्तं मधुमन्तमन्त्रिभिः मधुमन्तमिति मधुमन्तम् अन्त्रिभिर्दुहन्त दुहन्त्यद्रिभिरद्रिभिर्दुहन्ते अन्त्रिभिरित्यद्रिभिः जप्स्वा अप्सु दुहन्ति दुहन्त्यप्सु अप्सुऋषभं ऋषभमप्सा अप्सुऋषभम् अप्सृत्यपसु ऋषभन्दश दश ऋषभं ऋषभन्दश क्षिपः क्षिपो दशदशक्षिपाः क्षिपाः सोम सोमेन्द्रमिन्द्रं सोम सोममादयन् मादयन् सोम सोमादयन् मादनं दैव्यं दैव्यं मादयन् मादयं दैव्यं दैव्यञ्जनं जनं दैव्यञ्जनं जनं सिन्धारिव जनन्दनं सिन्धारिव सिन्धारिवोर्मिरोर्मिः सिन्धारिव सिन्धारिवोर्मिः सिन्धारिवेति सिन्धाः इव ओर्मिः पवमानः पवमानवोर्मिरोर्मिः पवमानः पवमानो अरसत्यर्षति पवमानः पवमानो अरससे ऋषसीत्यर्षसि प्रभोवन्ततोवन्त प्रप्रसोमस्य सोमस्य पवमानस्य पवमानस्य सोमस्य सोमस्य पवमानस्य पवमानस्योर्मज ऊर्मजः पवमानस्य पवमानस्योर्मजाः ऊर्मय इन्द्रस्येन्द्रस्योर्मय ऊर्मय इन्द्रस्य इन्द्रत्यजन्ते जन्तेन्द्रत्येन्द्रस्य जन्ते जठरं जठरं यन्ति यन्ति जठरं दशरं सुमेतदन्तुमेततो दशरं दशरं सुपेशसः सुपेशस इति सुपेशसः दध्नायत् यद्यते एवन्ने एता पुन्ने एता एमे वन्ने एताः नीता यशसा यशसोन्नीता यशसा पुन्ने एता इत्यत नेताः यशसा गवाङ्गवान् यशसा यशसा दानाय दानाय शूरं शूरं दानाय दानाय शूरं शूरं
रुदमन्दिषु रुदमन्दिषः शूरं शूरमुदमन्दिषुः उदमन्दिषुता सुता उदमन्दिषु रुदमन्दिषु सुता उदमन्दिषुरुद्युत अमन्दिषुः इति सुता ह्यच्छाच्छाहे सोमो हि सोमः सोमः कलशान् कलशान् सोमः सोमः कलशान् कलशान् अशिष्यदत् कलशान् कलशान् अशिष्यदत् अदस्य ददत्योऽस्य ददसस्य ददत्याः अशिष्य ददित्यस्य दत् योदनाप्योद्योन नवोढा वोढा नवोढा रघुवर्तने रघुवर्तनिर्वोढा वोढा रघुवर्तनेः रघुवर्तनिर्वृषा वृषा रघुवर्तनी रघुवर्तनिर्वृषा रघुवर्तनिरिते रघुवर्तनेः वृषा देवानां देवानामथाथा देवानां देवानामुभयस्योभयस्य देवानामुभयस्य जन्मनो जन्मन उभयज्जोभयज्जन्मनः जन्मनो विद्वान् विद्वान् जन्मनो जन्मनो विद्वान् विद्वान् अश्नोत्यश्नोति विद्वान् विद्वान् अश्नोति अश्नोत्यमतो मतो अश्नोत्यश्नोत्यमताः अमत इत इतो ओमुत इतः इतश्च चेत इतश्च तजव्यद्द तजत् यदिकियत आनाः सोम सोमनो नः सोमा पवमानः पवमानः सोमतोमपवमानः पवमानः किर किर पवमानः पवमानः किर रावसो वसो किरकिरावसो इन्दोभवेन्दवेन्दो भव मघवा मघवा भव मघवा मघवेते मघवा मघिते महः वसवे वसवे वजोथो वजोथो वसवे वसवे सो वसवे वसवे सो चेतना चेतना सुचेतना चेतुना मामा चेतुना चेतुना मा नो मामना गजं नो गजं यमार आरे गयंगयमारे आरे अस्मदस्मदारे अस्मत् अस्मत्परा परास्मदस्मत्परा परादितः परापरादितः आनाः पूषा पूषानो नः पूषा पूषा पवमानः पवमानः पूषा पूषा पवमानः पवमानः सुरातयः सुरातयः पवमानः पवमानः सुरातयः मित्रो मित्रस्तु रातयन्तु रातयो मित्रः रातयते सो रातयाः मित्रो गच्छन्तु गच्छन्तु मित्रो मित्रो गच्छन्तु गच्छन्तु वरुणो वरुणो गच्छन्तु गच्छन्तु वरुणः वरुणस्तदोषसो वरुणो वरुणस्तदोषसः जोषसरिते स जोषसः बृहस्पतिर्मरुतो मरुतो बृहस्पतिर्बृहस्पतिर्मरुताः वायुर्वायुर्मरुतो मरुतो वायुः वायुरश्विनाश्विना वायुर्वायुरश्विना त्वष्टात्वष्टाश्विनाश्विनात्वष्टा सविता सविता त्वष्टा त्वष्टा सविता सुयमा सुयमा सविता सविता सुयमा सुजमा सरस्वते सरस्वते सुजमा सुजमा सरस्वते यमेते सुयमा सरस्वते सरस्वते द्यावा पृथिवी द्यावा पृथिवी उभे उभे द्यावा पृथिवी उभे इत्युभे द्यावा पृथिवी विश्वमिन्वे विश्वमिन्वे द्यावा पृथिवी द्यावा पृथिवी विश्वमिन्वे द्यावा पृथिवे द्यावा पृथिवे विश्वमिन्वे यमा विश्वमिन्वे विश्वमिन्वे यमा विश्वमिन्वे इति विश्वम् इन्वे यमा देवो देवो यमा देवः देवो अदितिरदितं देवो देवो अदितिः विधाता विधाता नितिरदितिर्विधाता विधाते विधाता भगवदशं सा प्रशंसा दृशंसा उरोरमृशंसा दृशंसा उरोर्वा अन्तरिक्षमन्तरिक्षमरोर्वा अन्तरिक्षम् विश्वे विश्वेऽन्तरिक्षमन्तरिक्षम् विश्वे देवा देवा विश्वे विश्वे देवाः पवमानं देवा देवा पवमानं दृढं पवमानं पवमानं दशन्ता विशन्ता विसोमस्तोमो साव्यसा विसोमाः ऋषो ऋषः सोमः सोमो ऋषः वृषा वृषा ऋषो ऋषो वृषा हरे राजे एव हरिर्हरे राजे एव तस्मो राजे
राजा इव अभ्या अभिदस्मो दस्मो अभिगागा अभ्या अभिगाः अधिकृतदिकृतत्यागा अधिकृतत् अधिकृतदिकृतदिकृतत् पुनानो वारं वारं पुनानः पुनानो वारं वारं परि परि वारं वारं परे पर्येत्येति परिपर्येति यज्ञदमव्यदमयज्ञदम् अव्ययं श्येन श्येनो अव्ययमव्ययं श्येनः श्येनो नयोनिं योनिं योनिं कृतवन्तं कृतवन्तं योनिं योनिं कृतवन्तं कृतवन्तमासदमासदं कृतवन्तमासदं कृतवन्तमिति कृतवन्तं मासदमित्यासदं कविर्मे सत्यामे सत्या कविः कविर्मे सत्या वेधस्या परिपरिवेधस्या वेधस्या पर्येष्येषि परिपर्येषि शिवाहिनं माहिनमेष्ये शिवाहिनं माहिनमत्याद्यो माहिनं माहिनमत्याः भ्रष्टो भ्रष्टो नमृष्टः अभ्या अभिवृष्टो वृष्टो अभिवादं वादमभ्या अभिवादं वाजमर्षस्य ऋषसि वाजं वाजमर्षसि ऋषसेत्यर्षसे अपसेधन् दुरिता दुरिता अपसेधन् अपसेधन् दुरिता अपसेधन्नित्यापसेधन् दुरिता सोम सोम दुरिता दुरिता सोम दुरिते दुहोतिता मृळय मृळय सोम सोम मृळय मृळयघृतं घृतं मृळय मृळयघृतं घृतं वसानो वसानो घृतं घृतं वसानः वसानः परिपरिवसानो वसानः परे यासि यासि परिपर्यासि यासि निर्निजं निर्निजं यासि यासि निर्निजं निर्निजमिते निजं पर्जन्यः पिता पिता पर्जन्यः पर्जन्यः पिता महिषस्य महिषस्य पिता पिता महिषस्य महिषस्य पर्णिनः पर्णिनो महिषस्य महिषस्य पर्णिनाः पर्णिनो नाभा नाभा पर्णिनः पर्णिनो नाभा नाभा पृथिव्याः पृथिव्या नाभा नाभा पृथिव्याः पृथिव्या गिरिषु गिरिषु पृथिव्या पृथिव्या गिरिषु गिरिशक्षजं क्षजं गिरिश गिरिशक्षजं क्षयं दधे दधे क्षयं क्षयं दधे तथ इति दधे सार आप आपस्वसार स्वसार आप अभ्या अभ्याप आप अभे अभिगागा अभ्या अभिगागा उत तगागा उत सरन्न सरन्नुतो सरन्न अतरन्थं समतरन्नतरन्थं संग्रामभिर्ग्रामभिः संग्रामभिः ग्रामभिर्नसते नसते ग्रामभिर्ग्रामभिर्नसते ग्रामभिरिति ग्रामभिः नसते वीते वीते नसते नसते वीते वीते अध्वरे ध्वरे वीते वीते अध्वरे ध्वर इत्यध्वरे जायेव पत्यो पत्यो जायेव जायेव पत्यो राजे वेदे जाया इव पत्यावध्यति पत्यो पत्यावधि अतिशेवसे बाध्यतिशेव सेवमंहसे मंहसे शेव सेवमंहसे मंहसे भद्राजाः भद्राजा मंहसे मंहसे भद्राजाः गर्भगर्भपत्राय पत्राय गर्भ गर्भसृटहे सृटहे गर्भगर्भसृटहे नहि प्रवे विप्रवे विष्णहि शृणहि प्रवे प्रमेमित आदिते अन्तर्बाणेषु बाणेष्वन्तरन्तर्बाणेषु वाणेषु प्रप्रवाणेषु वाणेषु प्रतरतरप्रतरा चरासु सुचरतरासु सुजीवसे जीवसे सुजीवसे जीवसे निन्द्यो निन्द्यो जीवसे जीवसे निन्द्यः जीवसे निन्द्यो निन्द्यो जीवसे जीवसे निन्द्यः अनिन्द्यो वृदने वृदने निन्द्यो निन्द्यो वृदने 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 सोम सोमजागृहे जागृहे सोम सोमजागृहे तथा पूर्वेभ्यः पूर्वेभ्यो तथा तथा पूर्वेभ्यः तथा अवृद्ध्रो वृद्धस्तरसास्तरसा अवृद्ध्रः अवृद्धन्तहत्रसान्तहत्रसा अवृद्ध्रो वृद्धन्तहत्रसाः सहस्रसा इति सहस्रासाः पर्यया इति परे अजाः वाजमिन्दो वाजं वाजमिन्दो इति इन्दो एवाप
पवस्वैवैवापवस्व पवत्ततु पिताय पवत्तु पिताय नव्यसे नव्यसे सुविताय सुविताय नव्यसे नव्यसे तव नव्यसे तव व्रतं व्रतं तव तव व्रतं व्रतमन्वलो व्रतमनो अन्वाप आपोन्वन्वापः आपत्तदन्ते आपत्तदन्ते इति सजन्ते पवित्रं ते पवित्रं ते विदतन्ते विदतं विततं ब्रह्मणो विततं ब्रह्मणः ब्रह्मणस्पते पते ब्रह्मणस्पते प्रभुः पते पते प्रभुः प्रभर्गात्राणि प्रभर्गात्राणि गात्राणि परे गात्राणि परे विश्वता विश्वताः दत्ततनोर्नना दत्ततनोरदत्ततनोर्ना आमो अश्नुते आमो अश्नुते श्रुतास इत् वहन्तस्तत् पवित्रं तपोस्तपोष्पवित्रम् पवित्रं विदतं विदतं पवित्रं पवित्रं विदतं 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 दिवः दिवस्पदे पदे दिवस्पदे शोचं तः पदे पदे शोचं शोचं अस्या दन्तवस्तन्तवस्यास्य दन्तवः विदन्तवस्तन्तवो वे व्यस्तिरन्नस्तिरन् विव्यस्तिरन् नित्यस्थिरन् यस्यास्यामस्त्यवञ्चस्य अस्य पवितारमस्यास्य आशवः पवितारं पवितारमाशवः पवितारमिते पवितारम् आशवो दिवो दिव आशवो दिवः पृष्ठं दिवो दिवस्पृष्ठम् पृष्ठमध्यति पृष्ठमधि तिष्ठं जच्छतिष्ठन्ते चेतसा चेतसा तिष्ठन्ति चेतसा चेतसा दुषसा उषसोरुषदुषसा प्रश्नः प्रश्नेः प्रियः प्रश्निरग्रियः उक्षोक्षाग्रिज उक्षा विभक्त्युक्षोक्षा विभक्ति भुवनानि विभर्ति भुवनानि भुवनानि वाजाजुः मायाविनो मायाविनविते मायाविनः अस्यास्य ममिरे अस्यास्य अस्यास्य मायया नृचक्षसो मायया नृचक्षतः पितरः नृचक्षतः पितराः नृचक्षस इति नृचक्षसः गर्भं पितरः गर्भम् सर्व इच्छेच्छागं सर्व इच्छा पदमत्यां पदमत्यास्य रक्षति रक्षत्यस्यास्य रक्षति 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 पाते देवानां पाति देवानां जनिमानि जनिमानि अद्भुत इत्यद्भुतः रिपं गृह्णाति रिपं निथजा रिपं निथजा निथयेते निथजा सुकृत्तमा निधापतिः निधापतिरिते निधापतिः सुकृत्तमा मधुनः सुकृतमा इति सुकृततमाः भक्षं मधुनो भक्षमासता भक्षमासता विष्मः महिमहि तद्मा दैव्यं सद्मदैव्यं नभो दैव्यं नभः नभो
परिपरिवसानो वसानः परे यास्यध्वरमध्वरं यास्यात्यध्वरं राजा पवित्ररथ पवित्ररथो राजा राजा पवित्ररथः पवित्ररथो वाजं वाजं पवित्ररथः पवित्ररथो वाजं पवित्ररथ इति पवित्ररथः वाजमारुहोरुह आवाजं वाजमारुहः आरुह आरुहः सहस्रवृष्टिः सहस्रवृष्टिररुहोरुहः सहस्रवृष्टिः सहस्रभृष्टजसे जजसे सहस्रभृष्टः सहस्रभृष्टजसे सहस्रवृष्टिरिति सहस्रवृष्टिः जजमिश्रमश्रवा जजसे जजमिश्रवाः बृहद्बृहच्छ्रवश्रवा बृहदिते बृहत् पवस्वदेवमादनो देवमादनः पवस्वदेवमादनः भमातनो वितरषणन् वितरषणं देवमातनो देवमातनो वितरषणिः देवमादन इति देवमादनः वितरषणिरप्सा अप्सा वितरषणिर्वितरषणिरप्सा अप्सा इन्द्रायेन्द्राय अप्सा अप्सा इन्द्राय इन्द्राय वरुणाय वरुणायेन्द्रायेन्द्राय वरुणाय वरुणाय वाजमे वाजमे वरुणाय वरुणाय वाजमे वाजवे कृसेनो नः कृसेनाः अद्याद्यनो नो अद्य अद्यवरिवो वरिवोऽद्याद्यवरिवः वरिवस्वस्तिमत्स्वस्तिमद्वरिवो वरिवस्वस्तिमत् स्वस्तिमदुरुक्षिता उरुक्षितौ स्वस्तिमत्स्वस्तिमदुरुक्षितौ स्वस्तिमदिति स्वस्तिमत् उरुक्षितौ गणेः गणेह्युरुक्षिता उरुक्षितौ गणेः सुरक्षिता वित्युरुक्षितौ गणेः दैव्यं दैव्यं गणेः गणेः दैव्यं दैव्यञ्जनं दैव्यं दैव्यञ्जनं जनविजनम् आयोय आयः यस्तस्थौ तस्थौ जातस्तस्थौ तस्थौ भुवनानि भुवनानि तस्थौ तस्थौ भुवनानि भुवनान्यमर्त्यो मर्त्यो भुवनानि भुवनान्यमर्त्यः मर्त्यो विश्वानि विश्वान्यमर्त्यो मर्त्यो विश्वानि विश्वानि गोमत्तमो विश्वानि विश्वानि सोमाः सोमः परिपरि सोमः सोमः परि परितानि तानि परिपरितानि तान्यर्षत्यर्षति तानि तान्यर्षति ऋषतेत्यर्षते कृण्वन् सङ्कृतं सङ्कृतं कृण्वन् कृण्वन् सङ्कृतं सङ्कृतं वितृतं वितृतं सङ्कृतं सङ्कृतं वितृतं सङ्कृतमिति संकृतं वितृतमभिष्टजे भिष्टजे वितृतं वितृतमभिष्टजे वितृतमिति वितृतम् अभिष्टद इन्दुरिन्दरभिष्टजे भिष्टद इन्दोः इन्दुस्य शक्तिसि शक्तिन्दुरिन्दुस्य शक्ति शक्युषतमुषतं शक्यसि शक्युषतं शक्तेति शक्ति तन्ननो शतमुषसन्ना सूर्यः सूर्यो नन सूर्याः सूर्य इति सूर्याः विद्युता योगोभिर्गोभिर्योगोभिः सृज्यते सृज्यते गोभिर्गोभिसृज्यते औषधेष्वौषधेषु सृज्यते वृज्यत औषधेषु ओषधीष्वा देवानां देवानामौषधीष्वोषधीष्वा देवानां देवानां सुम्ने सुम्ने देवानां देवानां सुम्ने सुम्रजन् निषजन् सुम्ने सुम्र इषजन् उमावसरिद्युपावसुः विद्युता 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 भवते भवते विद्युता विद्युता भवते विद्युता भवते धारजा धारजा भवते भवते धारजा धारया सुतः सुतो धारया धारया सुतः इन्द्रमिन्द्रं सुतस्तुत इन्द्रम् इन्द्रं सोमः सोम इन्द्रमिन्द्रं सोमाः मादयन् मादयन् सोमत्तमा मादयन् मादयन् दैव्यं दैव्यं मादयन् मादयन् दैव्यं दैव्यन्दनन्दनं दैव्यन्दनं जनमिदिदनम् एतस्यस्य एषस्यः सोमः सोमस्यस्य सोमाः सोमः पवते पवते सोमः सोमः पवते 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 त्रजुध्यन् वानोहन् वानस्तः त्रजुच्छात्रजुध्यन् वानः सहस्रजिदिति सहस्रजित् वानो वाचं वाचं हिन्वानो हिन्वानो वाचं वाचमिशिरामिशिरां वाचं वाचमिशिरां शिराम सर्पुधाम सर्पुधमिशिराम शिराम सर्पुधाम् सर्वसमित्युषः बुधम् इन्दोत्तमुद्रां समुद्रमिन्दरिन्दोत्तमुद्राम् समुद्रमुदुत्समुद्रं समुद्रमुद तुदियर्ते जर्तुदियर्ते वायुभिर्यर्ते यर्ति वायुभिः वायुभिरेन्द्रस्येन्द्रस्य वायुभिरेन्द्रस्य वायुभिरिति वायुभिः इन्द्रस्य इन्द्रस्याद्यहार्देन्द्रस्येन्द्रस्य हार्दे कलशेषु कलशेषु हार्दिहार्दिकलशेषु
एतते अभित्यञ्जमभ्या अभित्य जङ्गावागावस्त्यञ्जङ्गावाः पयसा पयसा गावो गावः पयसा पदोवृथं पदोवृथं पदसा पदसा पदोवृथम् पयोवृथं सोमं सोमं पयोवृथं सोमं पदोवृथमिते पदः वृथम् सोमं श्रीणन्ति सोमं सोमं श्रीणन्ति मतिभिः श्रेणन्ति मतिभिः सर्विदं मतिभिः सर्विदं मतिभिरिते पतेभिः सर्विदमिति स्वाहाविदं धनञ्जयः पवते पवते धनञ्जयो धनञ्जयः पवते जयमिति धनं जयः पवते कृत्यः कृत्यः पवते पवते कृत्याः कृत्योरसोरसः कृत्यः कृत्योरसाः विप्रो विप्रो रसो रसो विप्राः कविः कविर्विप्रो विप्रः कविः कविः काव्येन काव्येन कविः कविः काव्येन काव्येनास्वच्चना स्वश्चना काव्येन काव्येनास्वश्चना स्वश्चना इति स्वाहतनाः इन्द्राय सोम सोमेन्द्रायेन्द्राय सोम वसुषुतः सुसुतः सोमस वसुषुतः सुषुतः परि परि सुसुतः सुषुतः परि सुसुत इति सुसुतः परिश्रम श्रम परि परिश्रम स्रवापापस्रवस्रवापा मीवा पापामीवा अमेवा भवतु भवत्वमेवामेवा भवतु भवतु रक्षसा रक्षसा भवतु भवतु रक्षसा रक्षसा दहनः रक्षसा रक्षसा सः सहेति सः माते ते माते रसस्य रसस्य ते रसस्य रसस्यमत्सद रसस्यमत्सदा द्वयाविनो मत्सदमत्सदद्वयाविनः द्वयाविनो द्रविणस्वन्तो द्रविणस्वन्तो द्वयाविनो द्रविणस्वन्तः द्रविणस्पन्द इहेह द्रविणस्पन्दो द्रविणस्पन्द इह हन्तु तन्विः हन्तु सन्विन्दव इन्दवः सन्तु सन्विन्दवः इतेन्दमः अस्मान् समर्ये समर्ये अस्मान् समर्ये मर्येपममान समर्ये समर्येपममान समर्य इति समर्ये पवमान चोदज चोदज पवमान चोदज दक्षो दक्षश्चोदय चोदय दक्षः दक्षा देवानां देवानां दक्षो दक्षा देवानां देवानामस्यसि देवानामसि यस्य सेः प्रियः प्रियो हि प्रियः प्रजामतो मदः प्रजः प्रजामदाः इति मदाः छत्रोञ्जहि जहि तत्रोन शत्रो ग्रभ्या अभिशत्रोन् छत्रो ग्रहि अभ्याभन्दना जतो भन्दना जत अभ्याभन्दना जतः आभन्दना यतः भन्दना जतः पिब पिब भन्दना जतो भन्दना जतः पिब भन्दना यत इति भन्दना यतः पिबेन्द्रेन्द्र पिब पिबेन्द्र इन्द्रसोमं सोममिन्द्रेन्द्र सोमं सोममव सोमं सोममव अवधो नो वा बलः वृथो वृथो नो वृथाः जहि जहि वृथो जहि जहेत जहे अदब्ध इन्दविन्दो दब्धो दब्ध इन्दो इन्दो पवसे पवस इन्दविन्दो पवसे इन्दो पवसे मदिन्दमो मदिन्दमः पवसे पवसे मदिन्दमः मदिन्दम आत्मात्मा मदिन्दमो मदिन्दम आत्मा मदिन्दम इति मदिन्नतमः आत्मेन्द्रस्येन्द्रस्यात्मात्मेन्द्रस्य इन्द्रस्य भवति भवेन्द्रस्येन्द्रस्य भवसे भवसि धासि धासि भवसि भवति धासि उत्तम उत्तमो धासिरुत्तमः उत्तम इत्युत्तमः अभिस्वरन्तस्वरन्त्यभ्या अभिस्वरन्ते स्वरन्ति बहवो बहवः स्वरन्ति बहवः बहवो मनीषिणो मनीषिणो बहवो बहवो मनीषिणाः मनीषिणो राजानं मनीषिणो राजानं राजानमस्यास्य राजानं राजानमस्य अस्य भुवनस्यास्यास्य भुवनस्य भुवनत्यनिं सते निंसते भुवनत्य भुवनत्यनिं सते निंसत इति निंसते सहस्रणीसत्सहस्रणीसत्सहस्रणीसश्चतथारः सहस्रनीत इति सहस्रनीतः तथारो अद्भुतोऽद्भुतशतथारस्ततथारो अद्भुतः शतधार इति शतधारः इन्द्राजेन्द्राजाद्भुतोऽद्भुत इन्द्राज इन्द्रायेन्दुरिन्दुरिन्द्रायेन्द्रायेन्दुः
पवते पवत इन्द्रिन्दः पवते भवते काम्यं काम्यं भवते भवते काम्यं काम्यं मधुमधु काम्यं काम्यं मधु मध्विति मधु क्षेत्रं क्षेत्रं ददन्दनं क्षेत्रं क्षेत्रमभ्या अभिक्षेत्रं क्षेत्रमभि अभ्यर्षार्षाभ्या अभ्यर्षा हर्षादयन् ददन् अपो अपददन् ददन् तपः अप उरु उरु मपो ओप उरुं पुरन्नो अनपुरमुरन्नाः गातं गातं नो गातं गातं गृण सोममेघ्वः सोम सोममेघ्वः इति मेध्वः कनिक्रदत् कलशे कलशे कनिक्रदत् कनिक्रदत् कलशे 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 गोभिरज्यते ज्यते गोभिर्गोभिरज्यते जसे विद्यज्यसे जसेवि या अव्यजमव्यजं विव्या अव्यजम् अव्ययं समया समयाव्ययमव्ययं समया समजावारं वारं समजा समजावारं वारमर्षस्य रक्षसि वारं वारमर्षसि रषसेत्यर्षसे परमृज्यमानो अत्यात्या परमृज्यमानो परमृज्यमानो अत्यात्यानात्यात्यान इन्द्रस्य सोम सोमेन्द्रस्येन्द्रस्य सोम जठरे जठरे सोम सोम जठरे समक्षरोक्षरस्सं समक्षरः समक्षरोक्षरस्सं समक्षरः दिव्याय दिव्याय पवस्व पवस्व दिव्याय जन्मने जन्मने दिव्याय दिव्याय जन्मने स्वादु स्वादु जन्मने जन्मने स्वादु स्वादुन्द्राजेन्द्राय स्वादुन्द्राय सुभवेतु नाम्ने सुभवेतु नाम्ने इन्द्रायेन्द्राय सुभवेतु नाम्ने सुभवेतु नाम्न इति सुभवेतु नाम्ने मित्राय मित्राय स्वादु स्वादु मित्राय वरुणाय वरुणाय मित्राय मित्राय वरुणाय वरुणाय वायवे वायवे वरुणाय वरुणाय वायवे वाजवे बृहस्पतये बृहस्पतये वाजवे वाजवे बृहस्पतये बृहस्पतये मधुमान् मधुमान् बृहस्पतये बृहस्पतये मधुमान् मधुमान् अदाभ्योदाभ्यो मधुमान् मधुमान् अदाभ्यः मधुमानिति मधुमान् अदाभ्य इत्यदाभ्यः मृजन्ति मृजन्त्यत्यमत्यं मृजन्ति कलशे कलशे ददन्ति मृदन्ति कलशे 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 दशक्षिपः क्षिपो दशदशक्षिपाः प्रक्षिपः क्षिपः प्रविप्राणां विप्राणां प्रविप्राणां मदयो मदयो विप्राणां विप्राणां मदयाः वाचो वाचो मपजो मपजो वाचाः तैरते वाचो वाचैरते इते रते अभ्या अभिपमाना अभि अभ्यर्षं चर्षं जभ्या अभ्यर्षन्ते स्तुतिमेन्द्रमिन्द्रमस्वस्तिं षष्ठतिमेन्द्रम् इन्द्रम् इन्द्रं विशन्ति विशन्तेन्द्रमिन्द्रं विशन्ति मदिरासो मदिरासो विशन्ति विशन्ति मदिरासाः इन्दवा मदिरासो मदिरास इन्दवः इदेन्दवः अभ्या अभिपमानः पवमानो अभि अभ्यर्षार्षाभ्या अभ्यर्षा वर्षा सुवेद्यं सुवेद्यमर्षार्षा सुवेद्यमर्वे मर्वें सुवेद्यं सुवेद्यमर्वे उर्वेङ्गव्योतिङ्गव्योतिमर्वे मर्वेङ्गव्योतिं महिमहि धर्म इति स प्रथाः अस्यास्य परिशोधिरस्यास्य परिशोधिः परिशोधिरेशत परिशोधिरेशता शतेन्दविन्दवेदते शतेन्दो इदेन्दो मराधनन्द
धनं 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 त्वजा त्वजा धनं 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 धनमिति धनं वृषभः विचक्षणो विचक्षणो वृषभो वृषभो विचक्षणः विचक्षणोरोरतरोरतद्विचक्षणो विचक्षणोरोरतत् विचक्षण इति विचक्षणः रोरतद्विव्यरोरतरोरतद्वे दिवो दिवो विदिवः दिवोरोतना दिवो दिवोरोतना कविः कवीरोचना कविः कवियते कविः राजा पवित्रं पवित्रं राजा राजा पवित्रं पवित्रमन्तरे पवित्रं पवित्रमते पेजोषं पेजोषं दिवो दिवः पेजोषं पीयूषं दुहते दुहते पीयूषं पीयूषं दुहते रक्षसो रक्षसो दुहते दुहते रक्षसः रक्षसहिते रक्षसः दिवो नाके नाके दिवो दिवो नाके नाके मतजिह्वा मतजिह्वा नाके नाके मतजिह्वा मतजिह्वा असष्टतो असष्टतो मतजिह्वा मतजिह्वा असष्टताः मतजिह्वा इति मतजिह्वा असष्टतो अवेना वेना असष्टतो असष्टतो अवेनाः वेना दुहन्ति दुहन्ति वेना वेना दुहन्ति क्षणमुक्षणं दुहन्ति दुहन्ति क्षणं क्षणं गिरिष्ठां गिरिष्ठा मुक्षणं मुक्षणं गिरिष्ठा गिरिस्थामिते गिरिस्था अप्सुद्रप्सं द्रप्समप्सा अप्सुद्रप्सम् अप्सिद्यपसो द्रप्सं वा प्रधानं प्रधानं द्रप्सं द्रप्सं वा प्रधानं प्रधानं समुद्रे समुद्रे प्रधानं वा प्रधानं समुद्रे प्रधानमिति प्रधानं समुद्र आसिन्धो सिन्धोरा समुद्रे समुद्र आसिन्धो आसिन्धो आरोर्मोर्मा सिन्धो सिन्धो आरोर्मा ओर्मा मधुमन्तं मधुमन्तमोर्मोर्मा मधुमन्तं मधुमन्तं पवित्रे पवित्रे मधुमन्तं मधुमन्तं पवित्रे मधुमन्तमिति मधुमन्तं पवित्र पवित्रे पवित्र नाके सुपर्णं सुपर्णं नाके नाके सुपर्णं पर्णमुपपत्तिवांसमुपपत्तिवांसं सुपर्णं सुपर्णमुपपत्तिवांसं सुपर्णमिते सुपर्णम् उपपत्तिवांसं गिरो गिर उपपत्तिवांसमुपपत्तिवांसं गिराः उपपत्तिवांसमित्युपपत्ते वांसं गिरो वेनानां वेनानां गिरो गिरो वेनानां वेदानामग्रपन्ता ग्रपन्त वेदानां वेदानामग्रपन्ता ग्रपन्त पूर्वे पूर्वे ग्रपन्ता ग्रपन्त पूर्वे पूर्वेर्ते पूर्वेः बृहन्ति बृहन्ति शिशुं शिशुं बृहन्ति हन्ति मतजा मतजा रिहन्ति रिहन्ति मतजाः परिप्लदं परिप्लदं मदया मदयः परिप्लदं परिप्रदं हिरण्यजं हिरण्यजं परिप्रदं परिप्रदं हिरण्यजं हिरण्यं चकुलं चकुलं हिरण्यं हिरण्यं चकुलं सकुलच्छामणि सकुलं सकुलं क्षामणि चामणिस्तां स्तां चामणि चामणिस्तां क्षामितस्थाम् ऊर्ध्वगं धर्वोन् धर्व ऊर्ध्वोन् धर्वः सर्वाध्यसगं सर्वागं सर्वाधे नाके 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 अस्थादस्थान् नाके नाके अस्थात् विश्वा विश्वास्तात् विश्वा विश्वारूपा रूपा विश्वा विश्वारूपा रूपा प्रतिदक्षाणः प्रतिदक्षाणो रूपा रूपा प्रतिदक्षाणः प्रतिदक्षाण अप्यास्य प्रतिदक्षाणः प्रतिदक्षाणो अस्या प्रतिदक्षाण इति प्रतिदक्षाणः अस्येत्यस्य शुक्रेण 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 ज्योतिषा ज्योतिषा शुक्रेण शुक्रेण ज्योतिषा ज्योतिषापि ज्योतिषा ज्योतिषापि यज्ञौरद्योद्विग्यज्ञौत् रोदसे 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 मातरा मातरा रोदसे रोदसे मातरा रोदसे मातरा तुजस्तुतर मातरा मातरा शुचेः प्रप्रदे आशवस्तेन आशवाः आशवः पवमान पवमान आशवः आशवः पवमान धीजवो धीजवः पवमान पवमान धीजवः धेजवो मदा मदा धेजवो धेजवो मदाः धीजवः अर्डन्दर्डन्ति मदा मदा अर्डन्ते रघुजा इवत्मनात्मना रघुजा इव रघुजा इवत्मना
सुवर्णा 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 दिव्या दिव्या सुवर्णा वर्णामसुमन्तो मसुमन्तत्तु वर्णात्तु वर्णामसुमन्तः वर्णा इति सुवर्णा मसुमन्त इन्दव इन्दवो मसुमन्तो मसुमन्त इन्दवः मधुमन्त इति मधुमन्तः इन्दवो मदिन्तमासो मदिन्तमास इन्दव इन्दवो मदिन्तमासः परि मदिन्तमासो मदिन्तमासः परि मदिन्तमास इति मदिन्नतमासः परिकोशं कोशं परिकोशं कोशमासुत आसुते कोशं कोशमासुते इत्यासते प्रप्रते सोमदासस्ते देवदासः सोमदिदासो मदिदासो मदासो मदासो मदिदासः आशवो दृक्षता दृक्षता आशवो दृक्षता रथ्यासो दृक्षता रथ्यासो तथा तथा रथ्यासो रथ्यासो तथा पृथगे पृथक् वत्सं वत्सं न वत्सं वयसाभ्या अभिपजसा वजसाभे वज्रणमिन्द्रमिन्द्रं वज्रणं वज्रणमिन्द्रम् इन्दवो मधुमन्तो मधुमन्त इन्दव इन्दवो मधुमन्तः मधुमन्त इति मधुमन्तः यानो अभ्या अभिजानो हि जानो अभे मादमर्षार्षपादं मादमर्षा स्वर्वित्कोशं स्वर्वित्कोशं कोशं दिवो दिवः कोशं कोशं दिवः अद्रिमातरमद्रिमातरं दिवो दिवो अद्रिमातरमित्यद्रे मातरं पवित्रे पवित्रे विषा विषा पवित्रे पवित्रे अध्यति पवित्रे पवित्रे अधे सानौ सानावद्यति सानौ सानो अव्यजे व्यजे सानौ सानो अव्यजे सोमः सोमोऽव्यजेव्यजे सोमाः पुराणः पुराणन्तमन्तमः पुराणः इन्द्रियायेन्द्रियाय पुराणः पुराण इन्द्रियाय इन्द्रजाय इन्द्रजाय प्रप्रते अश्विने पवमान पवमानाश्विने राश्विने पवमाना तेजवो तेजवः पवमान पवमान तेजवः दिव्या दिव्या तेजवो तेजवो दिव्याः दिव्या अग्रन् अग्रन् दिव्या दिव्या अग्रन् पयसा पयसा सृग्रन् सृग्रन् पयसा पयसाधरे मणिधरे मणिपदसा पदसाधरे मणि आन्तरन्तः प्रप्रान्तः स्थाविरे स्थाविरे रुषजरुषजस्थाविरे सृक्षता सृक्षतस्थाविरे स्थाविरेल सृक्षता अजय जय दृक्षता दृक्षताजय भजन्ते ऋषिशान ऋषिशान भजन्ते भजन्ते ऋषिशान ऋषिशान वेधसो वेधस ऋषिशान ऋषिशान वेधसाः ऋषिशाने ऋषिशान वेधस इति वेधसाः विश्वाधामानि धामानि विश्वाधामानि धामानि विश्वदक्षो विश्वदक्षो धामानि धामानि विश्वदक्षः विश्वदक्षरुभ्भसो विश्वदक्षो विश्वदक्षरुभ्भसः विश्वदक्ष इति विश्वदक्षः प्रभो प्रभोररुभ्भसरुभ्भसः प्रभो नमस्ते प्रभो प्रभोस्ते तरस्ते ततः परिजन्ते जन्ते परिजन्ते केतवः केतवो यन्त्येन्द्रिकेतवः इति केतवाः पवसे पवसे व्यानशिर्व्यानशिः पवसे नशते आनशः सोम सोम पवसे पवसे सोमा धर्मभिर्धर्मभिर्धर्मभिः धर्मभिर्धर्मभिर्धर्मभिर्पदे धर्मभिः विश्वस्य विश्वस्य पतिर्पतिर्विश्वस्य भुवनस्य भुवनस्य विद्वद् विद्वद् भुवनस्य भुवनस्य राजसि राजसि भुवनस्य भुवनस्य राजसि राजसे राजसे उभयतः पवमानस्य पवमानस्य उभयतः पवमानस्य पवमानस्य रश्मया रश्मयः पवमानस्य पवमानस्य रश्मयाः रश्मयो ध्रुवस्य ध्रुवस्य रश्मयो रश्मयो ध्रुवस्य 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 ततः परिपरिसदः सदः परिजन्ते परिजन्ते केतवः केतवो यन्त्येन्द्रिकेतवः केतव इति केतवाः पवित्रे
पविध्यते पवित्रे पवित्रे असे विद्यते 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 प्रद्यते हरर हरर प्रद्यते प्रद्यते हरेः सत्ता सत्ता हरिहरि सत्ता सत्तानि सत्ता सत्तानि योना योनानि नियोना योना कलशेषु कलशेषु जोना जोना कलशेषु सीदति सीदति कलशेषु कलशेषु सीदति सीदते सीदते यज्ञस्य केतुः केतुर्यज्ञस्य यज्ञस्य केतुः केतुः पवते पवते केतुः केतुः पवते स्वध्वरः स्वध्वरः पवते पवते स्वध्वरः धरत्वमद्धरत्वद्धरत्वमाः इतेषु अध्वरः सोमा देवानां देवानां सोमत्वमा देवानां देवानामुपदेवानां देवानामुप उपजाति जात्युपजाति निष्कृतं निष्कृतं याति याति निष्कृतं निष्कृतमिति निःकृतं सहस्रधारः परिपरि सहस्रधारः सहस्रधारः परि सहस्रधार इति सहस्राधारः परिकोशं कोशं परिपरिकोशं कोशमर्षत्यर्षति कोशं कोशमर्षति अर्षति वृषा वृषा अर्षति अर्षति वृषा पवित्रं पवित्रं वृषा वृषा पवित्रं पवित्रमत्यति पवित्रं पवित्रमति येत्यत्यत्यत्येति राजा समुद्रं समुद्रं राजा राजा समुद्रं समुद्रं नद्या नद्यः समुद्रं समुद्रं नद्याः नद्यो नद्यो गाहते गाहते विविगाहते गाहते पामपाङ्गाहते गाहते ऊर्मिं सजते सजत ऊर्मिमूर्मिं सजते श्रितः सिन्धुषु सिन्धुषुश्रितः पवमानः पवमानः पवमानो अव्ययमव्ययं पवमानः पवमानो अव्ययम् अव्ययन्नाभानाभाव्ययमव्ययन्नाभा पृथिव्याः पृथिव्यानाभानाभा पृथिव्याः धरुणो पृथिव्या पृथिव्या धरुणाः धरुणो महामहाधरुणो धरुणो महः दिवो दिवो महो महो दिवः दिवः दिवो दिवो न नसादो स्तनयन् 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 स्तनजन्नदिक्रदनदिक्रदस्तनजन् स्तनजन्नदिक्रदत अधिक्रदद्योर्द्योरधिक्रदद्योस्तपद्योद्योश्च यस्य यस्य च यस्य दत्तपृथिवे पृथिवे दत्तदग्गपृथिवे पृथिवी पृथिवी च धर्मभिर्धर्मभिः धर्मभिरिति धर्मभिः दत्तदक्षं दक्षमिन्द्रस्येन्द्रस्यदक्षं धक्यं भवते भवते धक्यं धक्यं भवते पवते विवे विदत् पवते पवते विवे विदत् सोमः सोमो विवे विदत् विवे विदत् सोमः विवे विददिते वे विदत् पुनानः पुनानः सोमः सोमः पुनानः कलशेषु कलशेषु पुनानः कलशेषु सीदति सीदति कलशेषु कलशेषु सीदति सीदते यज्ञस्य यज्ञस्य ज्योतिर्यज्ञस्य पवते पवते दत्तदत्तदत्तस्य पवते मधु मधु पवते पवते मधु प्रजं प्रजं मसमस प्रजं प्रियं पिता पिता प्रियं प्रियं पिता पिता देवानां देवानां पिता पिता देवानां देवानां जनिता जनिता देवानां देवानां जनिता जनिता विभुवसर्जनिता जनिता विभुवसः विभवसरिते विभवसः तथा आतिरत्तं रत्तं तथा आतिरत्तं रत्नं स्वधयो स्वधयो रत्नं रत्नं स्वधयो स्वधजारपेत्यमपेत्यं स्वधजारपेत्यं पेत्यं मदिन्तमो मदिन्तमो पेत्यमपेत्यं मदिन्तमः मदिन्तमो मत्सरो मत्सरो मदिन्तमो मदिन्तमो मत्सरः मदिन्तम इति मदिन्तमः मत्सर इन्द्रज मत्सर मत्सर इन्द्रियः इन्द्रियोरसोरस इन्द्रिय इन्द्रियोरसः रसाः विक्रन्दन् कलशं कलशमभिक्रन्दन् अभिक्रन्दन् कलशम् अभिक्रन्दन्नित्याभिक्रन्दन् कलशं बाजी बाजी कलशं कलशं बाजी भाज्यरसत्यरसति भाजे भाज्यर्षते अर्षधिपतिः पतिरर्षत्यर्षधिपति दिवो दिवः पतिः पतिर्दिवः शतधारो दिवो दिवः शतधारः तदधारो विदक्षणो विदक्षणः तदधारो विदक्षणः इति शतधारः विदक्षण इति
तक्षणः मित्रस्य मित्रस्य हरिर्मित्रस्य मित्रस्य तदनेषु मित्रस्य तदनेषु सदनेषु सीदति सीदति सदनेषु सदनेषु सीदति सीदति मदमृजानो मरमृजानस्ते रदसेदति मदमृजानः मरमृजानो विभिरविभिर्मरमृजानो मरमृजानो विभिः अभिभिर्तिंसभिरभिभिरभिभिर्तिंसभिः वृषा पवमानः पवमानत्यन्थो नाम सिन्थो नाम पवमानः ऋषत्यग्रे ऋषत्यर्षत्यग्रे वाचो वाचो ग्रे ग्रे वाचः अग्रजो अग्रजो वाचो वाचो अग्रजः ग्रियो गोषो गोष्वग्रियो ग्रियो गोषो गच्छते गच्छते कोश गच्छते गच्छतीति गच्छति ग्रेवादत्याग्रेग्रेवादत्या वाजस्य भजते भजते वाजस्य वाजस्य भजते भजते महाधनं महाधनं भजते भजते महाधनं महाधनं स्वायुध स्वायुधो महाधनं महाधनं स्वायुधः महाधनमिते महाधनं स्वायुधः स्तोत्रभिः स्तोत्रभिः स्वायुधः स्वायुधः स्तोत्रभिः स्वायुध इते सो आयुधः स्तोत्रभिः पूयते पूयते स्तोत्रभिः स्तोत्रभिः पूयते भजते सोत्रभेः पूयते वृषा वृषा पूयते पूयते वृषा वृषा अयं मतवान् मतवान् अयमयं मतवान् मतवान् शकुनः मतवान् शकुनः मतवानिते मतवान् कुनो तथा तथा शकुनः शकुनो तथा हितो हितो यथा यथा हितः हितव्ये हितो हितव्ये ससार ससारो व्ये ससार पवमानः पवमानत्वसार ससार पवमानः पवमान ऊर्मिणोर्मिणा पवमानः पवमान ऊर्मिणा ऊर्मिणेत्योर्मिणा रोदसे रोदसे कृत्वा रोदसे रोदसे अन्तरान्तरा रोदसे रोदसे अन्तरा रोदसे इति रोदसे अन्तरा कवे कवेन्तरान्तरा कवे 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 शुचेः धिया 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 पवते पवते धिया धिया पवते पवते सोमः सोमः पवते पवते सोमः सोम इन्द्रेन्द्रतमन्तोम इन्द्रा इन्द्रतेत इन्द्रेन्द्रते इन्द्र द्रापिंवसानो वसानो द्रापिंवसानः वसानो ददतो ददतो वसानो ददतः विस्पृशन् यजतो विस्पृशन् विस्पृशमन्तरिक्षप्रा अन्तरिक्षप्राद विस्पृशमन्तरिक्षप्रा अन्तरिक्षप्रा भुवनेषु भुवनेष्वन्तरिक्षप्रा अन्तरिक्षप्रा भुवनेषु अन्तरिक्षप्रा इत्यन्तरिक्षप्रा भुवनेष्वर्पितोऽर्पितो भुवनेषु भुवनेष्वर्पितः इत्यर्पितः तद्दानो दद्दानस्वा अस्मद्दद्दानः ज्ञानो नभसा नभसा ज्ञानो ज्ञानो नभसा नभाभ्या अभिनभसा नभसाभे अभ्यक्रमेण क्रमेण अभ्या अभ्यक्रमेण क्रमेण रत्नं रत्नमक्रमेण क्रमेण रत्नं रत्नमस्यास्य रत्नं रत्नमस्यास्य पितरं पितरमद्याद्य पितरं पितरमाविवासति विवासत्या पितरं पितरमाविवासति विवासते विवासतीति विवासति सो अस्यास्य सो अस्या अस्य विषये विषयस्यास्य विषये विषयमहि महि विषयमहि महि शर्म शर्म महि महि शर्म धर्म यच्छति यच्छति धर्म यच्छति यच्छति यो यच्छति यच्छति यः यो अस्याद्ययो यो अस्या अस्य धाम धामास्यास्य धामा प्रथमं प्रथमं धाम धामं प्रथमं प्रथमं ज्ञानसे प्रथमं प्रथमं ज्ञानसे नस इति वि आनसे पदं यद्यत्पदं पदं यत् जनस्य अस्य परमे परमे स्यास्य परमे परमेभ्यामनि परमे परमेभ्यामनि मने दिवे आमने विश्वा विश्वा अतो विश्वा विश्वा अभ्या अभिविद्वा विश्वा अभि अभिसंसमभ्या संयाति जाति संसंयाति संयतः संयतो याति याति संयताः संयत इति संयताः अयासीदयासीत् प्रो अयासीत् प्रो इति प्रो अयासीदिन्दुरिन्दुरयासीदयासीदिन्दो
इन्द्रस्येन्द्रस्येन्दुरिन्दुरिन्द्रस्य इन्द्रस्य निष्कृतं निष्कृतमिन्द्रस्येन्द्रस्य निष्कृतं निष्कृतं सखा सखा निष्कृतं निष्कृतं सखा निष्कृतमिति निष्कृतं सखा सख्यः सखा सखा सख्योः सख्यन्न सख्यः सख्यन्न प्रनप्रा प्रमिनाति विनाति प्रप्रमिनाति विनाति संगिरं संगिरं विनाति विनाति संगिरं संगिरमिति संगिरं मर्य इव जुवतभिर्मर्य इव मर्य इव जुवतिभिः मर्य इवेति मर्याः इव जुवतभिस्तं संयुवतभिर्जुवतभिस्तं युवतिभिरिति युवतिभिः समर्षत्यर्षतिहं समर्षते अर्षति सोमः सोमो अर्षति सोमः सोमः कलशे कलशे सोमन्तोमः कलशे जुलयाम्ना जुलयाम्ना कलशे कलशे जुलयाम्ना अम्रापथा पथा सतजा अम्रा अम्रापथा याम्नेति शतयाम्ना पथेते पथा प्रप्रवाह बोधिजा अवबोधिजाः विपञ्जुमा विपञ्जुमा मन्द्रजुमा मन्द्रजुमा विपञ्जुमाः विपञ्जुमः पनस्युमः पनस्युमो विपञ्जुमो विपञ्जुमः पनस्युमाः संवसनेष्वक्रमुलक्रमः संवसनेषु संवसनेष्वक्रमः क्रमुरुचक्रमः मनीषा मनीषा सोमं सोमं मनीषा अभ्या अभिमनीषा मनीषा अभे अभ्यनोषदानोषदाभ्या अभ्यनोषदा अनुदस्तुभस्तुभानुदस्तुभाः भोभ्या अभिस्तुभस्तुभोभि अभिषेणवा धेनवाभ्या अभिषेणवाः धेनवः पयसा पयसा धेनवो धेनवः पयसा भजसे मीं भजसे मीं भजसा भजसे ीमशिश्रयरशिश्रयरे मीमशिश्रयोः अजस्रजरित्यजस्रजः आनो न आना न सोमसोमनो न सोमा संयतं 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 दिव्युषे संयतं संयतं दिव्युषे संयतमिति संयतं दिव्युषे दिव्युषे मिषन् इषमिन्दविन्दविषमिषमिन्दो इन्द्रापमत्तमत्वेन्दविन्दोपमत्वा पवत्वपमानः पवमानः पवत्वपमत्वपमानः पवमानो अस्त्रिषमस्त्रिषं पवमानः पवमानो अस्त्रिषम् अस्पृशमित्यस्पृशम् यानो न यानाः दोहते दोहते नो नो दोहते दोहते त्रिस्त्रिद्वोहते दोहते त्रिः त्रिरहन्नहं स्त्रिस्त्रिरहन्न अतस्तुजे क्षमत् क्षमदसस्तुजे क्षमत् क्षमदिति क्षमत् वाजवदिति वाजवत् मथमदिति मथमत् वृषामतेनां वृषा वृषामतेनां भवते विचक्षणो विचक्षणः पवते पवते विचक्षणः विचक्षण इति विचक्षणः प्रतरेता प्रतरेतान्धोन्धः प्रतरेता प्रतरेतेति प्रतरेता दिवो दिव उषस उषसो दिवः दिवः कलशान् कलशान् सिन्धोनां सिन्धोनां कलशान् तरिन्द्रस्येन्द्रस्यावेव तदवेव तरिन्द्रस्य हार्द्या विषन्ना विषन्हार्द्या विषन्निव्या विषन्नमते पवते मनेशभिर्मनेशभिर्मते पूर्व्यः पूर्व्यः पवते पवते पूर्व्यः कविर्नभेः कोशान् कोशान् परिपरिकोशान् अधिक्रदत्
जनयन् राम नाम जनयन् जनयन्मधुमधु जनयन् जनयन्मधु मसक्षरक्षरन्मसमसक्षरत् इन्द्रस्येन्द्रस्यक्षरक्षरदिन्द्रस्य इन्द्रत्यमाजोर्वाजोरिन्द्रत्यमाजोः सख्याय सख्याय वाजोद्वाजोत्सख्याय सख्याय कर्तवे कर्तवे सख्याय सख्याय कर्तवे इति कर्तवे अयं पुराणः पुराणो अयमयं पुनानः पुनानः पुनान उषसाः यो उषसव उषसोवे रोचयदयमयं रोचयद्रोचयदयम् अयं सिन्धुभ्यः सिन्धुभ्योऽयमयं सिन्धुभ्यः सिन्धुभ्यः अभवत् सिन्धुभ्यः अभवत् लोककृल्लोककृद्वभवदभवल् लोककृत् लोककृदिति लोककृत् सप्त दुदुहान आशिरमाशिरं दुदुहानो दुदुहान आशिरम् आशिरं सोमः सोम आशिरमाशिरं सोमः आशिरमित्याशिरम् हृदे हृदे सोमः सोम हृदे हृदय पवते पवते हृदय हृदय पवते चारु चारु पवते पवते चारु मत्सर मत्सरश्चारु चारु मत्सरः मत्सर इति मत्सरः मपवद्मपवद्मपवद्मपवमा दिव्येषु दिव्येषु सोम सोम दिव्येषु दिव्येषु धामसु धामसु दिव्येषु दिव्येषु धामसु धामसु जानस्तु जानो धामसु धामसु सृजानः धामद्विति धामसु जान इन्द्रविन्दो सृजानस्रजान इन्दो कलशे कलश इन्दविन्दो कलशे कलशे पवित्रे पवित्रे कलशे कलशे पवित्रे पवित्रे पवित्रा सेन्द्रस्येन्द्रस्य दढरे दढर इन्द्रत्येन्द्रत्य दढरे कनिक्रदरे कनिक्रदन्द्रभिर्नभः कनिक्रदन्द्रभेः यतो यतो इन्द्रभेः सूर्यमारोहजोरोहज सूर्यं सूर्यमारोहयः रोहजो दिवे दिव्यरोहजो रोहजो दिवे अद्रभिर्दुदद्दुदाद्रभिरद्रभिर्दुतः पवसे पवसे सुतः सुतः पवसे पवित्रे पवित्रे पवसे पवसे पवित्रे पवित्रां इन्दविन्दो इन्दविन्दव पवित्रे पवित्रां इन्दो इन्दविन्द्रस्येन्द्रस्येन्दविन्दविन्द्रस्य इन्दो इन्दो इन्द्रत्यकठरे एष कठरेष्विन्द्रत्येन्द्रत्यकठरे एषो विषन्ना विषन् जठरे जठरे विषन्ना विषन्नित्या विषन् ऋजक्षा स्वन्तं ऋजक्षा ऋजक्षा अभव भव ऋजक्षा ऋजक्षा अभवः ऋजक्षा इति ऋजक्षा विचक्षण विचक्षण भवो भवो विचक्षण विचक्षण सोम सोम विचक्षण विचक्षण सोम विचक्षणेति विचक्षण सोम गोत्रं गोत्रं सोम सोम गोत्रं गोत्रमङ्गिरोभ्याङ्गिरोभ्य गोत्रं गोत्रमङ्गिरोभ्यः अङ्गिरोभ्योरुणोरुणोरङ्गिरोभ्योङ्गिरोभ्योरुणः अङ्गिरोभ्यैत्यङ्गिरःभ्यः अवरुणोरपापा अवरुणोरुणोरपा अवेद्यपान् त्वां सोमत्वां पवमानं पवमानं सोम सोम पवमानं पवमानं स्वाद्य स्वाद्या अपवमानं पवमानं स्वाद्या स्वाध्यान्मनस्वाध्याद्वाध्यानो स्वाद्या इति सो आद्या विप्रासो विप्रासोन्मनो विप्रासः अमदन्नमद्यमाः सुपर्णं सुपर्णस्त्वां त्वां सुपर्णः सुपर्ण आभरत भरता सुपर्णः सुपर्ण आभरत सुपर्ण इति सुपर्णः आभरत अभरद्दिवो दिवो अभरदभरद्दिमः दिवस्परि परि दिवो दिवस्परि परेन्दविन्दो अपरिपरेन्दो इन्दो विश्वाभिर्विश्वाभिरिन्दविन्दो विश्वाभिः इन्दो इदेन्दो विश्वाभिर्मतिभिर्मतिभिर्विश्वाभिर्विश्वाभिर्मतिभिः
मतिभिः परिष्कृतं परिकृतं मतिभिर्मतिभिः परिष्कृतं परिकृतमिति परिकृतं पुनानं पुनानं परि पुनानं परि परिवारे वारे परिवारे वार ऊर्मिणोर्मिणा वारे वार ऊर्मिणा हरिं ऊर्मिणोर्मिणा हरिं हरिं नमन्ते नमन्ते हरिं हरिं नमन्ते अभिनमन्ते नमन्तेभ्यः अभिनमन्ते नमन्तेभ्ये अभिदप्तसप्ताभ्यः अभिदप्ता जय नमः सप्त जय जय नमः उपस्थे उपस्थे अध्यक्षुपस्थ उपस्थे अधे उपस्थे अध्याजव आजवोऽध्यध्याजवः आजवः कविं कविमाजव आजवः कविं कविमृतत्य ऋतत्य कविं कविमृतत्य ऋतस्य यो नायो न ऋतस्य